संस्कृताय प्रिय मित्राणि, आज पुनः मैं आप सभी के समक्ष प्रस्तुत हुआ हूं और संस्कृत गंगा दारागंज प्रयागराज में आप सभी का स्वागत एवं अभिनंदन है। और पुनः इस संस्कृत संभाषणस्य कक्ष्यायाम् अपि भवतां सर्वेषां स्वागतम् अभिनंदनं च अस्ति। तो अद्य वयं पुनः अग्रे पठामः और प्रतिदिनम् एवमेव वयं क्रमशः इत्युक्ते प्रथम भागः, द्वितीयः भागः, तृतीयः भागः एतादृशी वयं प्रतिदिनं कक्षां कुर्मः। तो अद्य पुनः अस्माकं 7 अस्ति संख्या भागस्य। तो वयं प्रथमं ध्येयमन्त्रः वदामः, पुनः वयम् अग्रे चलामः। तो ध्येयमन्त्रम् उक्त्वा वयं कक्ष्यायाः आरम्भं कुर्मः। तो अत्र ध्येयमन्त्रम् अस्ति, भवन्तः पश्यन्तु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य कृते संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानम् आहुतं मन्ये, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। तो इदानीं वयं पूर्वतन स्मरणं कुर्मः, अर्थात पूर्वपाठे वयं आम न व इति पठितवन्तः। तो आम न व भवन्तः कदाचित सम्यक अभ्यासं कृतवन्तः स्युः। आप सभी लोगों ने अच्छे से उसका अभ्यास किया होगा। और आम न व बहुत ही सरल पाठबिंदु है। यथा इदानीं वदामि चेत् दूरवाणी वा, तो आम दूरवाणी। करांशुकं वा, आम करांशुकं। युतकं वा, न करांशुकं, न करांशुकं। ठीक है, स्पष्ट, मतलब गड़बड़ नहीं करना है। देखिए, अभ्यास में अपने वार्तालाप में गड़बड़ नहीं करना है। कोई चीज है तो उसमें आम लगाना है हमें, और अगर कोई चीज नहीं है और उसमें आपको संशय है तो उसमें क्या करना है, हमें न लगा देना। न, ये चीज नहीं है, ये चीज है। न युतकम, न करांशुकम एवं। ठीक है, तो बिना विलंब किए हुए हम अग्रिम पाठ को पढ़ेंगे। और आप ये देखिए, आपकी स्क्रीन में अस्ति अस्ति नास्ति। अद्य वयं किं पठामः? अस्ति नास्ति। तो अस्ति नास्ति भवन्तः अस्ति नास्ति एव यद हम उक्तवान तद भवन्तः अर्थम तस्य ज्ञातवन्तः स्युः। आप उसका अर्थ सभी समझ गए होंगे सिर्फ अस्ति नास्ति के बोलने से ही। तो अस्ति अर्थात है और नास्ति अर्थात नहीं है। तो इदानीं किम किम अस्ति, किम किम अस्ति तस्मिन् विषये वयं वदामः। अभी क्या क्या है उस विषय में हम लोग बोलेंगे। तो पश्यन्तु, तालः अस्ति, तालः अस्ति, दर्पणः अस्ति, आसन्दः अस्ति, नेयदीपः, अनिलकोशः, अनिलकोशः, हाँ सर्वे उच्चैः वदन्तु, सः अस्ति। विद्युत्कोशः, हाँ विद्युत्कोशः अस्ति। दन्तकूर्चः अस्ति, अत्र अस्ति दन्तकूर्चः। दन्तकूर्चः अस्ति। स्थालिका अस्ति। चषकः अस्ति। सिक्तवर्तिका अस्ति, हाँ सिक्तवर्तिका अस्ति। लेखनी अस्ति और घटी अस्ति। इदानीं किं किम् अस्ति वयम् उक्तवन्तः। इदानीं पश्यन्तु, संगणकम्। अभी जो प्रात्यक्षिकम अस्ति इत्युक्ते आपके वो सम्मुख है, हम उसी को अस्ति में प्रयोग करेंगे। ऐसा नहीं कि कोई चीज नहीं और आपने उसको कह दिया अस्ति। हाँ, मान लीजिए प्रकोष्ठ है, रूम है और उसमें आपके पंखा नहीं लगा है, आपने कहा व्यजनम अस्ति। हाँ, तो पश्यन्तु संगणकम, संगणकम अस्ति, सम्यक् संगणकम अस्ति।
दूरवाणी दूरवाणी अस्ति, कर्गदम कर्गदम अस्ति, अंकनी अंकनी अस्ति। पश्यन्तु अत्र अत्र साहब भैया अस्ति, साहब भैया अस्ति, साहब महोदयः अस्ति, भगिनी अस्ति, आरती आरती भगिनी, सविता भगिनी सविता भगिनी अस्ति, शकुंतला शकुंतला भगिनी अस्ति, हाँ बिंदु इंदु भगिनी इंदु भगिनी अस्ति, विद्युतम अस्ति, व्यजनम अस्ति। इदानीं प्रकोष्ठे किं किम् अस्ति? व्यजनम अस्ति, टोपिका, पश्यन्तु अत्र टोपिका, टोपिका अस्ति, हाँ गोलदीपः अस्ति, सम्यक् गोलदीपः अस्ति, दूरदर्शनम दूरदर्शनम अस्ति, अत्र वयं वदामः ध्वनि विस्तारक यंत्रम, माइक को हम क्या कहते हैं? हाँ ध्वनि विस्तारक यंत्रम अस्ति। अत्र दर्पणः अस्ति, पश्यन्तु अत्र दर्पणः दर्पणः अस्ति, पश्यन्तु दर्पणः अस्ति, कंकतम कंकतम कदाचित् नास्ति, हाँ कंकतम नास्ति। इदानीं पश्यन्तु पुस्तकं संभाषण शब्दकोशः अस्ति, हाँ विद्युत कोशतंत्री अस्ति, विद्युत कोशतंत्री अस्ति। इदानीं हाँ कंकणं पश्यन्तु, कंकणं कंकणम् अस्ति, सम्यक् कंकणम् अस्ति। एवं एवं वयं वदामः, सम्यक् ज्ञातवन्तः सर्वे? एवं एवं वयं वदामः, यद् अस्ति तस्मिन् विषये अस्ति प्रयोगं कुर्मः। अस्तु, इदानीं नास्ति तस्मिन् विषये वदामः। कथं? तो पश्यन्तु, तालः अस्ति, कुञ्चिका नास्ति, तालः अस्ति, कुञ्चिका नास्ति। पुनः पश्यन्तु, दर्पणः अस्ति, दर्पणः अस्ति, कंकतं नास्ति, दर्पणः अस्ति, कंकतं नास्ति। इदानीम् आसन्दः आसन्दः अस्ति, शिक्षकः गुरु महोदयः नास्ति, सम्यक् आसन्दः अस्ति, गुरु महोदयः नास्ति। नेयदीपः किं नास्ति? हाँ तैलं नास्ति, नेयदीपः अस्ति, तैलं नास्ति, सम्यक्। इदानीं पश्यन्तु, अनिलकोशः अस्ति, अनिलचुल्लिः, अनिलकोशः अनिलचुल्लिः, अनिलचुल्लिः नास्ति। अनिलचुल्लिः मैंने पूर्व में भी आप सभी को बताया है कि अनिलचुल्लिः अर्थात चूल्हा, ठीक है, गैस चूल्हा। इदानीं पश्यन्तु, विद्युत्कोशः अस्ति, विद्युत्कोशः अस्ति, किं नास्ति? करदीपः नास्ति, करदीपः अर्थात टॉर्च, ठीक है। तो विद्युत्कोशः अस्ति, करदीपः नास्ति, नास्ति, सम्यक्। इदानीं वयं नास्ति उपरि वयं अभ्यासं कुर्मः। पश्यन्तु, दन्तकूर्चः, दन्तकूर्चः अस्ति, हाँ सः भैया वदति दन्तफेनः नास्ति, दन्तफेनः नास्ति। इदानीं स्थालिका, हाँ स्थालिका अस्ति, भोजनं नास्ति, सम्यक्। सर्वे अवगच्छन्ति? स्पष्टता भवति सर्वेभ्यः? सम्यक्, उत्तमं। चषकः अस्ति, हाँ जलं नास्ति, हाँ चायं नास्ति, चषकः अस्ति, हाँ अस्माकं साहब भैया अस्ति, संपूर्ण इत्युक्ते पूर्ण चषकं पिबति चायं। तो इदानीम् एतदर्थं वदति चषकः अस्ति, चायं नास्ति, सम्यक्। शरबत को तद् पेयं, पेयपदार्थं, हाँ यथा कोल्ड ड्रिंक भवति, शीत पेयं वयं वदामः। तो ठंडा शरबत है तो शीत पेयं वयं वक्तुं शक्नुमः, शीत पेय हम लोग बोल सकते हैं उसे। पश्यन्तु, सिक्तवर्तिका, सिक्तवर्तिका अस्ति, हाँ अग्निपेटिका, अग्निपेटिका माचिस, हाँ अग्निपेटिका नास्ति। इदानीं लेखनी अस्ति, पुनः पूर्णी, हाँ पुनः पूर्णी अहम् उक्तवान् पूर्वतन पाठे, पुनः पूर्णी अर्थात रिफिल, हाँ तो लेखनी अस्ति, पुनः पूर्णी
नास्ति। सम्यक, हाँ जी, हाँ, लेखनी अस्ति पुस्तकम नास्ति, अर्थात लेखनी तो है लेकिन लिखने के लिए पुस्तक नहीं है, नास्ति। अस्तु, इदानीं घटी पश्यन्तु, घटी अस्ति विद्युत कोशः नास्ति, किन्तु विद्युत कोशः अस्ति, हाँ, सूची अपि अस्ति, तो किं वदामः, घटी अस्ति भित्तिः नास्ति, अर्थात घटी तो है लेकिन हमें टांगने के लिए उसके लिए क्या, दीवार नहीं है। हाँ, बहुत सारी जगहों पे भाई टांगने लिए होता है लेकिन उचित दीवार नहीं होती टांगने के लिए, तो क्या, तो घटी अस्ति भित्तिः नास्ति। सम्यक, इदानीं पश्यन्तु, कोशः, कोशः अस्ति, हाँ, धनं नास्ति, कोशः अस्ति धनं। इदानीं दूरवाणी अस्ति धनं नास्ति, दूरवाणी है लेकिन फोन कॉल करने के लिए रिचार्ज अथवा धनमेव भवति वार्ता कर्तुं, धनम् अस्ति चेत् वयं वार्तां कुर्मः, हाँ, तो धनं नास्ति। हाँ, पुनः पश्यामः, विद्यालयः अस्ति गुरुमहोदयः नास्ति। हाँ, इदानीं स्यूतः, स्यूतः अस्ति किन्तु अत्र पुस्तकं नास्ति, पश्यन्तु रिक्तः अस्ति, नास्ति, स्यूतः अस्ति पुस्तकं नास्ति, पुस्तकं नास्ति। सम्यक, अग्रे जी, मुखावरणं, कोरोना अस्ति मुखावरणं नास्ति। सम्यक, कोरोना तो अस्ति किन्तु मुखावरणं नास्ति, मुखावरणं, मुखावरणम, अवर्णः, अवर्णम, अवर्ण, हाँ, मुखावरणम एवं। सम्यक, इदानीम् अग्रे पश्यामः, पश्यन्तु, किमस्ति, वृक्षः अस्ति, हाँ, वृक्षः अस्ति फलं नास्ति। सम्यक, पश्यतु, हाँ, पुष्पम् अपि वक्तुं शक्नुमः, हाँ, फलम एव नास्ति, तावत् एव, इतना ही। पश्यन्तु, चषकः, कियत् बृहत् चषकः अस्ति, साहब भैया ने कल एक बृहत् चषकः का वीडियो बनाया, हाँ, बृहत् चषकः, तो चषकः अस्ति, हाँ, चषकः अस्ति, क्षीरं नास्ति, दुग्धम नास्ति, तक्रम नास्ति, हाँ, बोलने के लिए बहुत सारी वस्तुएं हम लोग प्रयोग, उष्ण जलम नास्ति एवं वक्तुं शक्नुमः, शीतल किं शीतपेयं नास्ति। हाँ, पुनः अग्रे पश्यन्तु, वृष्टिः अस्ति छत्रं, हाँ, छत्रं नास्ति, एतदर्थं रोदनं करोति। पश्यतु, वृष्टिः भवति छत्रं नास्ति अतः रोदनं करोति। हाँ, इदानीं पश्यन्तु, दन्तफेनकम् अस्ति, हाँ, दन्तफेनकं तु अस्ति किन्तु दन्तकूर्चः नास्ति। सम्यक्, सर्वेभ्यः स्पष्टता भवति, हाँ, उत्तमम्। इदानीं पश्यन्तु अग्रे, कारयानम् अस्ति, हाँ, पश्यन्तु, कारयानम् अस्ति किन्तु चालकः, हाँ, कारयानम् अस्ति चालकः नास्ति, अथवा कारयानम् अस्ति यात्रिकः, हाँ, यात्रिकः नास्ति, अथवा कारयानम् अस्ति तैलं नास्ति, हाँ, तैल बिना चलिष्यति वा, नहीं, न चलिष्यति, तो कारयानम् अस्ति तैलं नास्ति एवं। अस्तु, पश्यन्तु, गृहम् अस्ति, अर्थात् क्षम्यतां, प्रकोष्ठः अस्ति, किं न, हाँ, प्रकोष्ठः अस्ति, व्यजनं नास्ति, हाँ, पश्यतु, प्रकोष्ठः अस्ति, भार्या नास्ति, हाँ, शीतयन्त्रं, हाँ, प्रकोष्ठः अस्ति, पश्यतु, प्रकोष्ठः अस्ति, किम किम। इदानीं यदि हम अगर बोलें कि अब इस प्रकोष्ठ में क्या क्या है, आप सभी को स्पष्ट दिख रहा होगा ना, तो पश्यन्तु, सुखासनं, प्रकोष्ठः अस्ति, सुखासनम् अस्ति, हाँ, पुनः वातायनम् अस्ति, खिड़की, वातायनं खिड़की, हाँ, पुनः पश्यन्तु, दूरदर्शनम् अस्ति, हाँ, दूरदर्शनम् अस्ति, पुनः इतोपि किं किम् अस्ति, तो हाँ, पुस्तकम् अस्ति, कूपी अस्ति, हाँ,
कूपी अस्ति, इतोपि गोलदीपः अस्ति, चित्रम् अस्ति, शीतयन्त्रम् अस्ति, अत्र स्थापितम् अस्ति शीतयन्त्रम्, एक निमेष, हाँ अत्र शीतयन्त्रम् अस्ति, सम्यक्, मूर्तिः अस्ति, सर्वम् अस्ति, तो एवं अस्ति, अस्ति प्रयोगः एतत्, हाँ कटः, कटः अस्ति, कटः अर्थात दरी, कालीन, जो भी हम उसे बोलते हैं अपने शब्दों में, तो उसका हम प्रयोग करेंगे। पुनः अग्रे वयं पश्यामः, अत्र पश्यन्तु विद्यालयः अस्ति, हाँ शिक्षकः नास्ति, हाँ अथवा विद्यालयः अस्ति, छात्रः, किन्तु छात्रः तु अस्ति, पश्यतु गच्छति विद्यालयं, हाँ छात्रः अस्ति, हाँ छात्रः अस्ति, शिक्षकः नास्ति, विद्या नास्ति, हाँ नास्ति, अस्ति नास्ति, सम्यक्। इदानीम् अग्रे पश्यन्तु, ग्रामः, ग्रामः अस्ति, मन्दिरं नास्ति, सम्यक्, ग्रामः दृश्यते, ग्रामः अस्ति, किन्तु मन्दिरं नास्ति, वृषभः अस्ति, वृषभः अस्ति, धेनुः अस्ति, कृषकः अस्ति, कृषिक्षेत्रम् अस्ति, कृषिक्षेत्रम् अस्ति, कृषिक्षेत्रम् अस्ति, हाँ पुनः गृहमपि अस्ति, गृहम् अस्ति, सम्यक्। इदानीं गृहम् अस्ति, मार्गः अपि अस्ति, मार्गः अस्ति, कूपः नास्ति, किं नास्ति, ग्रामः अस्ति किन्तु कूपः नास्ति, ग्रामः अस्ति कूपः नास्ति, एवं, हाँ महिषी नास्ति, महिषी नास्ति, ग्रामः अस्ति, महिषी नास्ति, हाँ कुक्कुरः नास्ति, इतोपि किं किं नास्ति, कदाचित् विद्युतमपि नास्ति, पश्यन्तु अस्ति वा, विद्युत स्तंभः, अर्थात जो विद्युत के खंभे होते हैं, विद्युत स्तंभः नास्ति, ग्रामः अस्ति किन्तु विद्युत स्तंभः नास्ति, सम्यक्। इदानीम् अग्रे चलामः, तो पश्यामः अग्रे किम् अस्ति, हाँ अग्रे तो पुनः इतोपि किं किम् अस्ति वयं वाक्यानि वदामः, अस्तु। यथा साहब भैया एकं वाक्यं वदति, हाँ एकं वाक्यं, हाँ हाँ बालिका अस्ति, बालकः नास्ति, हाँ भगिनी एकं वाक्यं, भवन्तः अपि एकमेकं वाक्यं लिखन्तु, वदन्तु, अथवा स्वटिप्पणी पुस्तिकायां लिखन्तु, हाँ जी, हाँ लेखनी अस्ति, पुस्तकं नास्ति, जी भगिनी, हाँ दूरवाणी अस्ति, धनं नास्ति, हाँ विद्यालयः अस्ति, शिक्षिका नास्ति, इतोपि वाक्यानि, जी, हाँ कंकतम, दर्पणः अस्ति, कंकतम नास्ति, हाँ इतोपि, हाँ गोलदीपः अस्ति किन्तु दण्डदीपः, हाँ नेयदीपः नास्ति, हाँ गृहम् अस्ति, नेयदीपः नास्ति, हाँ इदानीं गृहम् अस्ति, पिता नास्ति, अथवा पिता अस्ति, भगिनी नास्ति, हाँ जी, हाँ स्थालिका अस्ति, भोजनं नास्ति, इतोपि कोशः अस्ति, हाँ नगरम अस्ति, अच्छा नगरम यदि भवति, नगरम अस्ति चेत, तो अभी नगर है और नगर में क्या क्या नहीं हम लोग बोल सकते हैं क्या, हाँ कूपः नास्ति, बोल सकते हैं क्या क्या नहीं है, नास्ति, हाँ किम, खरः इत्युक्ते गर्धवः, गर्धवः नास्ति, हाँ सम्यक्। अग्रे, हाँ सकटः, हाँ नगरम अस्ति किन्तु सकटः, जी, हाँ ग्रामः अस्ति, चौरः नास्ति, इतोपि भगिनी, नगरम अस्ति, किं किं नास्ति तत्र, चिकित्सालयं, नगरम अस्ति, चिकित्सालयं नास्ति, हाँ इतोपि,
हाँ, रेल स्थानकम, नगरम अस्ति रेल स्थानकम नास्ति। सम्यक। हाँ हाँ, इतोपि हाँ, नगरम अस्ति महाविद्यालयः नास्ति, अथवा नगरम अस्ति विश्वविद्यालयः नास्ति। इतोपि नगरे किं किं न भवति? हाँ, नगरम अस्ति स्वच्छता नास्ति। नगरम तु अस्ति किंतु बहु मलिनं नगरम अस्ति। हाँ, नगरम अस्ति सभ्यता नास्ति। बहु सुंदरम, बहु उत्तमं, समीचीनं वाक्यं। हाँ हाँ, नगरम अस्ति नदी नास्ति। सम्यक्, उत्तमम्। अग्रे इतोपि। हाँ, नगरम अस्ति आरक्षकः नास्ति। हाँ, गृहम् अस्ति द्विचक्रिका नास्ति, अथवा गृहम् अस्ति कारयानं। हाँ, पुनः नगरम अस्ति उद्यानम वायुयानम, अथवा लोक स्थानकम नास्ति। नगरम अस्ति लोक स्थानकम, अर्थात जैसे हम रेलवे स्टेशन बोलते हैं वैसे ही बस स्टेशन बोलते हैं, है ना। बहुत बहुत बोलते भी हैं, भैया चलो भैया बस अड्डा चलना है, बस अड्डा। हाँ, कहाँ चलेंगे? बस अड्डा चलना है या बस स्टेशन चलना है। तो लोक स्थानकम, लोकयान स्थानकम, ये भी हम बोल सकते हैं, लोकयान स्थानकम। जी, इतोपि वाक्यानि। हाँ, बहुत सुंदरम भगिनी। रुग्णः अस्ति औषधम नास्ति, अथवा रुग्णः अस्ति चिकित्सकः नास्ति। बहुत सुंदरम साहब भैया। वृद्धः अस्ति सेवकः नास्ति। हाँ, बहुत सुंदरम। इसी प्रकार आप सभी को वाक्य चिंतन करके, अपने आप जब चिंतन करके आप जब लिखते हैं ना, तो आपके मुख में तो भाषा आती है और एकदम चिंतन शक्ति भी। अब जैसे कोई भी आप, जैसे अभी आवासीय वर्ग होते हैं संस्कृत के, तो जब वहाँ व्यक्ति 10 दिन पूरे आवास में रह लेता है और वापस घर जाता है, तो उसे जो भी चिंतन होता है ना, संस्कृत में होता है। वो स्वप्न भी देखता है तो संस्कृत का स्वप्न देखता है। इस प्रकार, ठीक है। तो आशा है आप सभी को अस्ति नास्ति बहुत ही अच्छे से समझ में आया होगा, और आप सभी वाक्य में भी प्रयोग करेंगे। अब जैसे बाहर हैं तो आप वाक्य में कर सकते बालकः अस्ति एवं आसंदः अस्ति, ऐसे हम लोग सभी लोग बाहर प्रयोग करेंगे वाक्य के रूप में, अपनी वार्तालाप के रूप में। ठीक है, तो आज इतना ही। पुनः मिलामः। अत्र धन्यवादः सर्वेषां कृते। पुनर्मिलामः। नमः संस्कृताय।